शान्ताकारं भुजकशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघं वरणं शुभांगं लक्ष्मीकांतं कमलनयनं योगिर्विद्यानगम्यं वन्दीर्विष्णोर्भवभयहरं सर्वलोकैकनाथम् शशङ्खचक्रं सकिरीटकुण्डलं सवीतवस्त्रं सरसीह्रक्षणं सहारवक्षं स्थलकौस्तुवाश्रियं नमामि विष्णुं शिरसां चतुर्भुजम् ॐ विश्वं विष्णु वषष्कारो भूतभव्यो भवत्प्रभु भूतकृतभूतबभो भावो भूतात्मा भूतभावनः भूतात्मां परमात्मां च मुक्तानां परमाङ्गतिः अव्ययः पुरुषोः साक्षी क्षत्रज्ञो क्षरहेव च जोगो जोगं विदां नेता प्रधानं पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्ताणु भूताधिनिधरं वयः सम्भवो भावनुर्भरता प्रभवः प्रभुरीश्वरः।